श्रीमद्भागवत महापुराणं प्रथमस्कन्दं षोडशोऽध्यायं 16வது अध्यायं। सूत उवाच ततः परीक्षिद्विजवर्यशिक्षया महीं महाभागवतः शशासः यथा हि सूत्यामभिजातकोविदाः समादिशन् विप्रमहद्गुणस्तथा स उत्तरस्य तनयामुपयेम इरावतीं जनमेजयादींश्चतुरः तस्यामुत्पादयत्सुतान् आजहाराश्वमेधां स्त्रीन् गङ्गायां भूरिदक्षिणान् शारद्वतं गुरुं कृत्वा देवा यत्राक्षिगोचराः निजग्राहौजसा वीरः कलिं दिग्विजये क्वचित् नृपलिङ्गधरं शूद्रं ग्नन्तं गोमिथुनं पदा। शौनक उवाच कस्य हेतोर्निजग्राह कलिं दिग्विजये नृपः नृदेव छिन्नधृक्शूद्रः कोऽसौ गां यः पदाहनत् तत्कथ्यतां महाभाग यदि कृष्णकथाश्रयम् अथवास्य पदाम्बोज मकरन्दलिहां सतां किमन्यैरसदालापैः आयुषो यदसद्ययः क्षुद्रायुषां नृणामङ्ग मर्त्यानामृतमिच्छताम् इहोपहूतो भगवान् मृत्युशामित्रकर्मणि न कश्चिन्म्रियते तावत् यावदास्त इहान्तकः एतदर्थं हि भगवान् आहूतः परमर्षिभिः अहो नृलोकेऽपीयेत हरिलीलामृतं वचः मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुषश्च वै निद्रया ह्रियते नक्तं दिवा च व्यर्थकर्मभिः। सूत उवाच यदा परीक्षित् कुरुजाङ्गले शृणोत् कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्तामनतिप्रियां ततः शरासनं संयुगशौण्डिराददे स्वलङ्कृतं श्यामतुरङ्गयोजितं रथं मृगेन्द्रध्वजमाश्रितः पुरात् वृतो रथाश्वद्विपपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः भद्राश्वं केतुमालं च भारतं चोत्तरान् कुरून् किं पुरुषादीनि वर्षाणि विजित्य जगृहे बलिं तत्र तत्रोपशृण्वानः स्वपूर्वेषां महात्मनां प्रगीयमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रातम् अश्वत्थाम्नोऽस्त्रतेजसः स्नेहं च वृष्णिपार्थानां तेषां भक्तिं च केशवे तेभ्यः परमसन्तुष्टः प्रीत्युज्जृम्भितलोचनः महाधनानि वासांसि ददौ हारान् महामनाः सारथ्यपार्षदसेवनसख्यदौत्य वीरासनानुगमनस्तवनप्रणामान् स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णोः भक्तिं करोति नृपतिश्चरणारविन्दे तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमन्वहं नातिदूरे किलाश्चर्यं यदासीत् तन्निबोध मे धर्मः पदैकेन चरन् विच्छायामुपलभ्य गां पृच्छति स्माश्रुवदनां विवत्सामिव मातरं धर्म उवाच कच्चिद्भद्रेणामयमात्मनस्ते विच्छायासि म्लायते षण्मुखेन आलक्षये भवतीमन्तराधिं दूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्न्यूनं शोचसि मैकपादम् आत्मानं वा वृषलैर्भोक्ष्यमाणम् आहोसुरादीन् हृतयज्ञभागान् प्रजा उतस्मिन् मघवत्यवर्षति अरक्ष्यमाणा स्त्रिय उर्विबालान् शोचस्यथो पुरुषादैरिवार्तान् वाचं देवीं ब्रह्मकुले कुकर्मणि अब्रह्मण्ये राजकुले कुलाग्र्यान् किं क्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वातैरवरोपितानि इतस्ततो वाशनपानवासः स्नानव्यवायोन्मुखजीवलोकं यद्वाम्पते भूरिभरावतारकृतावतारस्य हरेर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि
इदं ममाचक्ष्व तवाधिमूलं वसुन्धरे येन विकर्षितासि कालेन वा ते बलिनां बलीयसा सुरार्चितं किं हृतमम्ब सौभगम् धरण्युवाच भवान् हि वेदत्तत्सर्वं यन्मां धर्मानुपृच्छसि चतुर्भिर्वर्तसे येन पादैर्लोकसुखावहैः सत्यं शौचं दया क्षान्तिः त्यागः सन्तोष आर्जवं शमोदमस्तपःसाम्यं तितिक्षोपरतिश्रुतं ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिः धैर्यं मार्दवमेव च प्रागल्भ्यं प्रश्रयशीलं सह वोजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानोऽनहङ्कृतिः एते चान्ये च भगवन्नित्या यत्र महागुणाः प्रार्थ्या महत्त्वमिच्छद्भिः न वियन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमं देवान् पितॄन् ऋषीन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नाः सा श्रीः स्ववासमरविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी त्रीनत्यरोच उपलभ्य ततो विभूतिं लोकान् समां व्यसृजत् उत्स्मयतीं तदन्ते यो वै ममातिभरमासुरवंशराज्ञाम् अक्षौहिणीशतमपानुददात्मतन्त्रः त्वां दुःस्थमूनपदमात्मनि पौरुषेण सम्पादयन् यदुषु रम्यमबिभ्रदङ्गम् का वा सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यं समानमहरन् मधुमानिनीनां रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरेवं कथयतोः पृथिवीधर्मयोस्तदा परीक्षिन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वतीम् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे प्रथमस्कन्धे पृथिवीधर्मसंवादो नाम षोडशोऽध्यायः।